धन्यवाद वर्षिणी महोदय संयुक्त महोदय शुभ महोदय च नमस्ते सर्वेभ्यः मम नाम पृथ्वी सर्वेषां चतुर्थ संस्कृत सभायां स्वागतम् प्रथम कार्यक्रमः अस्ति विश्व संस्कृत वार्ता नमस्ते सर्वेभ्यः मम नाम दुर्गा वेंकटेश अहम् चेन्नई नगरे वसामि विश्व संस्कृत वार्तायां सर्वेषां स्वागतम् नमो नमः मम नाम पोन्मलर अहम् अपि चेन्नई नगरे वसामि इदानीं वयं विश्व संस्कृत वार्ताः पश्यामः अहर्निशम् अन्तरिक्षे अनेकाः अद्भुताः घटनाः सम्भवन्ति याः वयं खगोलघटनाः इति वदामः तादृशा एका घटना अस्ति महासंयोजनं 2020 एषा का इति इदानीं पश्यामः शनि अथवा बृहस्पतिः मध्ये सहस्रकोटिमैलपरिमितं दूरम् अस्ति परन्तु दिसंबर् मासे एकविंशतितमदिनाङ्के द्वौ ग्रहौ अपि पृथ्व्याम् आकाशे सूर्यास्तमन अनन्तरं बहु समीपे अद्रक्ष्यत् सम्पूर्णभारते उत्साहिनाः वैज्ञानिकाः खगोलवैज्ञानिकाः आकाशप्रेक्षकाः च बहु उत्साहेन एतत् महासंयोजनं दृष्टवन्तः शनि अथवा बृहस्पत्याः महासंयोजनं भूम्याम् आकाशे 800 वर्ष उपरान्त समृत्यन्नः भवति COVID-19 व्याधेः पश्चात् काले पृथिव्याम् आहारनियमाः आहारभोजनव्यवस्थायाः सार्वलौकिकदृष्टिः निखिलेन परिवर्तनम् अभवन्
भोजनशालाः पूर्वतनकाले सूक्ष्मभोजनविधि अनुभवं ददति स्म, परन्तु अद्यतनकाले गृहसमुद्दारः एव प्रसिद्धाः अभवन्। जनाः बहिः गन्तुं भोजनशालायां भोजनं स्वीकर्तुं न इच्छन्ति, स्वगृहे समीचीनं भोजनानि पचन्ति च। यूट्यूब् मध्ये उपस्थितेभ्यः बहूनि पाककृत्यः अवधारणं कृत्वा स्वगृहे पचन्ति। शाकभक्षता च आरोग्यभूतारब्ध आहाराः एव जनाः अद्यतनकाले रोचन्ते। मार्गभोजनं जनाः मध्ये अत्यन्त प्रसिद्धाः आसन्, परन्तु कोविड 19 रोगसङ्क्रमणकारणेन जनाः मार्गभोजनं त्यजन्ति। इतः परं सस्य आधारित आहाराः, गृहे कल्पित आहाराः, गृहे समुद्धार भोजनं, पाकपारङ्गत्वम् इत्यादयाः नियमाः जनाः मध्ये प्रसिद्धा भविष्यन्ति। संयुक्तराज्यमेरिकायाः प्राक्तनराष्ट्रपतिना प्रधानमन्त्रिणे नरेन्द्रमोदिने संयुक्तराज्यमेरिकाभारतयोः रणनीतिकसहयोगवर्धनाय लीजियन् आफ् मेरिट् इति सम्मानं प्रदत्तम्। चलनचित्रस्य अन्तिमसमाचाराः पश्यामः। आदिशङ्कराचार्यः 1983 वर्षे संस्कृतभाषायाम् अकरोत् प्रथमचलनचित्रात् आरम्भ अनेकचलनचित्राणि प्रियमानसम्, इष्टि, सूर्यकान्तः इत्यादयः आगतवन्तः। परन्तु 2020 वर्षे कोरोना काले बहूनि कष्टाः मध्ये महती आश्चर्यविषयः त्रीणि चलनचित्राणि अकुर्वन्। पुण्यकोटि नाम एकं जीवनसञ्चारणचलनचित्रम् एनिमेशन् फिल्म्, नमो नाम एकं भागवतपुराण आधारितचलनचित्रं च सामाजिकविषयवस्तु प्रकटित अगोचरार्णवः इति नाम एकं चलनचित्रं जनाः सन्दर्शनाय सिद्धाः सन्ति। एतानि चलनचित्राणि सर्वे संस्कृत उत्साहिनाः सम्प्रतिनन्दिताः। प्रधानमन्त्री नरेन्द्रमोदी 20-अधिक-2000तमाब्दीयस्य इण्डिया इण्टर्नेशनल् सैन्स् फेस्टिवल् इति भारतान्तर्राष्ट्रियविज्ञानोत्सवस्य शुभारम्भं विधास्यति। डिसेम्बर् 21 आरभ्य 25 उत्सवम् अप्रचलित्। आयोजनमाध्यमेन जनेषु सन्देशः प्रासार्यते यत् विज्ञानप्रवृत्तिकारणात् जनजीवनं कियत् सुकरं समृद्धम् इति। उत्सवे प्रमुखसङ्ख्यायां छात्राः, शिक्षकाः, वैज्ञानिकाः, अन्ये च जिज्ञासवासः भागत्वम् आवहन्ति। विज्ञानप्राविधिकमन्त्रिणा डाक्टर् हर्षवर्धनेन अत्र प्रसङ्गे उक्तं यत् यदि वर्षोऽयं विज्ञानस्य वर्षः उच्यते तर्हि न अत्र काभिः अतिशयोक्तिः, न केवलं भारते अपि तु विश्वस्मिन् अपि विश्वविज्ञानदृष्ट्या प्रगतिः जाता। इस्रो संस्थायाः हरित इन्धनम् उपयुज्य मानुष्यक आकाशयमन्, गगन्यान् नाम भारतस्य प्रथमयमन् विनियोगः, ह्यूमन् स्पेस् फ्लैट् मिशन्, पर्यावरणमित्रवत् इन्धनम्, ईको फ्रेण्ड्लि फ्यूयल् समीकरोमः इति इस्रो अध्यक्षः के शिवन् उक्तवान्। सः उक्तवान्, वयम् अन्तरिक्षक्षेपणयाम हैड्रोजन् पेराक्सैड् बेस्ड् मोनो प्रोपेल्शन् व्यवस्था अथवा हैड्रोजन् पेराक्सैड् इथनाल् सह उपयोगं कुर्मः, एतत् पर्यावरणमित्रवत् भवति, वैषकः न भवति इति। धन्यवादः पोन्मल महोदये, दुर्गा महोदये च। इदानीं पश्यतु गोपिका महोदया, रम्या महोदया च किं प्रस्तौति। नमो नमः सद्गुरुभ्यः, सद्गुरुभ्यो नमो नमः। नमो नमः सद्गुरुभ्यः, सद्गुरुभ्यो नमो नमः। नमो नमः, मम नाम गोपिका अस्ति। मम नाम रम्या अस्ति। अद्य आवां महाश्रेष्ठ महान्यानी सुखाचार्यवत् युडान्मत पिशाचवत् इति लोके सञ्चारणं कुर्वन् सदाशिव ब्रह्मेन्द्राल् स्वामेः एकां कथां कथाकालक्षेपरूपेण पश्यामः। मम अम्बा तस्य कथां कथयति, अहं तस्य नृत्यं करोमि। अहं सदाशिव ब्रह्मेन्द्राल् स्वामेः कृते एकां गीतां रचितवती। अहम् अधुना गायामि, अहं तस्य नृत्यं करोमि। जय जय आत्मगुरु, जय ब्रह्मकानकार गुरु,
दुःखं सुखं सर्वं अनित्यं भगवन् नाम नित्यं जय जय आत्मगुरु भक्त प्रेम बोधकं शांति सम्यक् स्वभावः क्रोध भयो निवारणीयं तमरसं पीतव्यम् जय जय आत्मगुरु जगत्पूर्वं जडं चित्प्रकाशमेव अच्युतम् ब्रह्मनिष्ठं भक्ताचार्यं जय जय आत्मगुरु जय ब्रह्मकान गुरु साधारणेन ज्ञानी रामस्य गानं वा कृष्णस्य गानं वा कुर्वन् आसन् सदाशिव ब्रह्मेन्द्राल् तु तैय तिगु दिगु तैय तिगु दिगु तत्तों तोमिति आनन्देन ब्रह्मगानं चकार सर्वं ब्रह्ममयं रे रे सर्वं ब्रह्ममयं रे रे तत्कीर्तनारम्भे एकस्मिन् दिने एकः नरः सदाशिव ब्रह्मेन्द्राल् पश्यति तं दृष्ट्वा सः अपहसति सः तस्य मनसि अवदत् एषः किमपि न जानाति वा हा हस्तं छेदनं करोमि तदा एव सः आ आ इति आक्रोशं भवति इति एकं खड्गम् आनीय छेदनं कृतवान् स्वामी तु चिन्न बाहुर्ननर्त अर्धहस्तं तत्र छेदनम् अभवत् परन्तु सः भगवन्नाम संकीर्तनं कुर्वन् उत्प्लावयति नरः तदा चिन्तितवान् अहो एतस्य आनन्दं नाशनं कर्तुं कोऽपि नार्हति नरः उपसदाशिवं आश्चर्यमयेन गत्वा आर्यस्य पादनमस्कारं कृतवान् यद्यपि भवतः हस्तस्य छेदनम् अभवत् तदापि भवान् हसन् भगवन्नाम संकीर्तनं करोति एतत् कथं शक्यते देहाभिमानं विना कथं भवान् वसति इति नरः प्राणं नाहं इन्द्रियं नाहं मनः अपि नाहं परमानन्दरूपोऽहमिति उक्तवान् स्वामिः जगत्पूर्वं जडं चित्प्रकाशमेव नित्यम् इत्यपि तम् उपदेशं कृतवान् परन्तु नरः नितरां खिन्नेन अभवत् अहो अहं तु भवते अपचारं कृतवान् तदा तस्य प्रत्युत्तरं दत्तवान् स्वामिः भोः चिन्ता मास्तु अहं मम योगबलेन मम हस्तं प्रतिप्राप्नोमि एतं दृष्ट्वा नरः तं नमस्कृत्य पुनः पुनः रुदितवान् सदाशिवब्रह्मेन्द्राल् नरम् अपि षज्जितम् अकारयति नरः अपि भगवते भक्तिप्राप्तवान् स्वागतं स्वागतं सदाशिव गुरो अवगतम् अवगतं राम भक्तिं प्राप्तं प्राप्तं गुरुकटाक्षं कुशलं कुशलं दर्शनमात्रेन इति गोपिका एका गीता नरः गायति इति भावयित्वा लिखितवती एषा सदाशिव ब्रह्मेन्द्राल् आर्यस्य एका कथा सदाशिव ब्रह्मेन्द्राल् आर्यस्य शान्तिः स्वभावेन एव नरः तस्य दोषम् अवगम्य क्षमां याचयति स्म नो चेत् सः तस्य दोषम् अवगन्तुं न शक्तवान् एषः शान्तिः स्वभावः कथं प्राप्यते अम्ब भगवन्नाम संकीर्तनेन एव सत्यम् एतत् सम्यक् आचरणं कर्तुं संस्कृतमपि पठनीयम् सदाशिव ब्रह्मेन्द्राल् आर्यस्य बहवः संस्कृतगीतानि सन्ति तान् श्रुत्वा वयं संस्कृतज्ञानम् अपि च रामभक्तिं प्राप्नुमः धन्यवादः
जयतु संस्कृतं जयतु भारतं धन्यवादः राम राम बहु उत्तमं धन्यवादाः महोदये एतस्यां संस्कृतसभायाम् अपि प्रश्नोत्तरी अस्ति माधवी महोदय अस्मान् त्रीन् प्रश्नानि पृच्छति उत्तराणि अन्ते महोदय वदिष्यति सर्वे श्रद्धया प्रश्नान् शृण्वन्तु नमस्सर्वेभ्यः मम नाम माधवी श्रीनिवासः अद्य वयम् एकां प्रच्छन्नक्रीडां क्विज़् कुर्मः वयं सम्यक् जानीमः यत् अस्माकं संस्कृतिः अतिपुरातनम् इति कियत् पुरातनम् इति पुनरेकवारम् एकेन ह्रस्वोदाहरणेन पश्यामः एकसहस्र षड्शत षड्षष्टितम अर्थात् 1666 वर्षे प्रमुखः वैज्ञानिकः इज़ाक् न्यूटन् एकम् आविष्कारं कृतवान् यदि सूर्यस्य श्वेतकान्तिं प्रकच्छतम् अर्थात् प्रिसम् द्वारा प्रसारितं कृतं चेत् सप्तवर्णाः आविष्कृताः भवन्ति इति अतः परमेव पाश्चात्येन एषः वैज्ञानिकविषयः ज्ञातम् अस्ति यत् सूर्यस्य कान्तिः सप्तवर्णाः सम्मिलितम् इति एवं स्थितौ युगान् पूर्वम् अरचत् एकं सूर्यस्य श्लोकं वयम् अद्यापि प्रतिदिनं पठामः एवमस्ति सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तत्र सूर्यस्य रथेः सप्त अश्वाः सन्ति इति उक्तमासीत् पश्यन्तु अन्यत् कापि संख्या नास्ति केवलं सप्त अश्वाः इति एषः कः अर्थः इति भवन्तः अवगच्छन्ति इति चिन्तयामि अतः यस्याः संस्कृत्याः प्रभावेण समग्रस्य विश्वस्य मार्गदर्शनं भवति तस्याः संस्कृत्याः वैभवं न केवलं भारते अपि तु भारतस्य बहिः द्रष्टुं शक्यते अतः अद्य वयं भारतस्य बहिः विद्यमान कश्चन प्रमुखदेवालयान् प्रति प्रच्छन्नक्रीडां कुर्मः भवन्तः सर्वे सिद्धाः इति चिन्तयामि आरम्भं कुर्मः प्रथमः प्रश्नः अपि सप्तसङ्ख्यासम्बन्धिता एव सप्तर्षिः इति सप्तमहापुरुषाः वेदकालात् शिवेन सह स्थित्वा पृथिव्याः रक्षणं कुर्वन्ति इति शास्त्रोक्तम् भारतदेशे एकः सप्तर्षि आलयः हरिद्वारे अस्ति भारतस्य बहिः अपि एकः सप्तर्षि आलयः अस्ति कुत्र अस्ति धन्यवादाः महोदये अग्रे एकं हास्यकणिकं पश्यामः नमो नमः नमो नमः आवां काञ्चित् हास्यकणिकाः वदिष्यावः काचित् अध्यापिका तस्याः कक्षायाः बालकं पृच्छति तव जनन्याः नाम किम् बालकः वदति मम जनन्याः नाम प्रिये अध्यापिका कथयति एवं वा बालकः भणति आम् मम पिता मातरं प्रिये इति आह्वयति अध्यापिका भाषते अस्तु तव जनकस्य नाम ज्ञातं वा बालकः वदति आम् ज्ञातम् मम जनकस्य नाम क्षमाप्रार्थी अध्यापिका पृच्छति क्षमाप्रार्थी सत्यं वदति वा बालकः वदति आम् मम पिता सदैव वदति अहं क्षमाप्रार्थी अस्मि अहं क्षमाप्रार्थी अस्मि इति बहु शोभनं मम प्रतिवेशिनी वीणा भवती स्मरति वा आम् तस्याः पुत्रः बहु असत्यं वदति खलु सत्यमेव तस्याः पुत्रः दिनेशः एकदा वीणाम् अपृच्छत् अम्बा भवत्याः केशाः यत्र तत्र श्वेतवर्णे अभवत् केन कारणेन वीणा अवदत् दिनेशः यदा त्वम् एकम् असत्यं वदति तदा मम एकः केशः श्वेतवर्णे परिवर्तते दिनेशः अवदत् अम्बा इदानीम् अहं जानामि मम माता महत्याः सम्पूर्णकेशाः केन कारणेन श्वेतवर्णे परिवर्तन्ति वाणी निरुत्तर भवति मौनेन स्वकार्यं करोति चतुरः दिनेशः भवती सत्यं वदति
एकदा काचित् वृद्धा महिला लोकयानेन मुंबईनगरतः नासिकनगरं गच्छन्ती आसीत्। सा चालकं पृच्छति इगत्पुरी कदा आगमिष्यति। चालकः वदति इगत्पुरी त्रिंशत् निमिषपूर्वमेव गतः। सा वृद्धा बहु कोलाहलं करोति। यदा इगत्पुरी आगच्छति तदा मां कथयतु इति अहं पूर्वम् एव अकथयम्। इगत्पुरीं प्रति यानं निवर्तय, शीघ्रमेव चालयतु। ततः किं भवति? चालकः इगत्पुरीं निवर्तयति वा? आम्, सः इगत्पुरी प्रति यानं चालयति। इगत्पुरीं प्राप्य तां वृद्धाम् अवदत् इगत्पुरी आगता, भवती अवतरतु इति। वृद्धा किं करोति जानाति वा? किं करोति सा? सा वृद्धा किञ्चित् गुलिकां जलेन सह स्वीकरोति, वदति च अधुना पुनः लोकयानं नासिक नगरं प्रति चालयतु। मम पुत्री कथितवती यदा इगत्पुरी आगच्छति तदा गुलिकां स्वीकरोतु इति। इदं कार्यार्थं सा एतावत् कोलाहलं कृतवती वा? समयमपि नष्टं कृता। सत्यम्। एकदा अहं फेस्बुक् गण मध्ये काचित् महिलया सह वार्तालापं कृतवती। सा पञ्चसप्ततिः वर्षीया वृद्धा आसीत्। ताम् अहं पितामही इति सम्बोधितवती। तदनन्तरं किम् अभवत् ज्ञातुम् इच्छति वा? आम्, वदतु वदतु। सा वृद्धा मां तस्या फेस्बुक् गणात् निष्कासितं कृतवती। सम्यक्। इति अद्यतनस्य हास्यकनिकाः। धन्यवादः। धन्यवादाः। उत्तमं, धन्यवादाः उमा महोदये, सुजाता महोदये च। इदानीं सुजना महोदय, सूर्यः महोदयः च एकं क्रीडां कुरुतः। नमस्ते, मम नाम सृजना। नमस्ते, मम नाम सूर्यः। संस्कृतम् अतीव पुरातनं वैज्ञानिक च भाषा अस्ति। संस्कृतं जानाति चेत् अन्यभाषा सुलभं भवन्ति। अद्य अवम् एकं क्रीडां खेलावः, खेलितुम् इच्छसि वा? आम्, इच्छामि। अहम् एकं संस्कृतपदं वदामि, भवान् समानार्थम् आङ्ग्लपदं वदतु। आम्। नाम, नेम। समा, सेम। मनु, मैन। आलोक, लुक। वाहक, वेहिकल। तारा, स्टार। नासिका, नोस। गो, गौ। द्वे, टू। त्रीणि, त्री। अष्ट, एट। सा, शी। ते, दे। तत्, That. तत्र। There. अहम्। I. वयम्। We. यूयम्। You. उत्तमम्। पुनर्मिलामः। पुनर्मिलामः। सूर्या, अद्य किं विषयं चिन्तयति? सोलार सिस्टम्। सौरमण्डलम्। सौरमण्डले कति ग्रहाः सन्ति? अष्ट ग्रहाः सन्ति। सम्यक्। कः ग्रहः बृहत् अस्ति? बृहस्पति। आम्, सम्यक्। बृहस्पति बृहत् अस्ति। पृथ्व्या एकादश कृत्वस् बृहत् अस्ति। कः ग्रहः मन्दं चलति? शनि। आम्, सम्यक्। शनिग्रहः नवविंशति वत्सरन् परिक्रमति सूर्यं। शनेः पदस्य अर्थं तदेव हि, मन्दं हि एव। अपर कोऽपि ग्रह नाम वदतु? वीनस्। शुक्रग्रह, तस्य वर्णः कः? वैट्। सम्यक्। शुक्रपदस्य अर्थं तदेव हि एव, वैट्, श्वेतवर्णः। भवान् अङ्गारकग्रहं जानाति वा? मार्स्। तस्य वर्णः कः? ओरेञ्ज्। सम्यक्। अङ्गारकमणि, अङ्गारकपदस्य च अर्थं तदैव हि एव, ओरेञ्ज्, केशरीवर्णः। सम्यक्। पुनर्मिलामः।
धन्यवादाः सूर्याः महोदय सृजना महोदये च अस्मभ्यम् अन्ताक्षरीक्रीडां बहु रोचन्ते इदानीं संस्कृतभाषायां सुभाषितानि उपयुज्य कथम् अन्ताक्षरीक्रीडा क्रीडिष्यन्ति इति पश्यामः नमस्ते अहं जामनगरतः मेघना अस्मि अत्र वयं सप्त जनाः मिलित्वा संस्कृत सुभाषितम् अन्ताक्षरीं क्रीडामः प्रथम मंडले एकं सुभाषितं वदति तत् श्रुत्वा अन्तिमं वर्णम् उपयुज्य द्वितीयं अनेकं सुभाषितं वदति एवमेव क्रमेण वयं क्रीडामः प्रारम्भे अहम् एकं सुभाषितं गायामि शृण्वन्तु अकृत्वा परसंतापम् अगत्वा खलनम्रताम् अनुत्सृज्य सतां वर्त्मा यत् स्वल्पमपि तद् बहु अन्तिम वर्णः ह अस्ति ह उपयुज्य का सुभाषितं वक्तुम् इच्छति अहं श्रावयितुम् इच्छामि हंसः श्वेतो बको श्वेतः को भेदो बकहंसयोः निरक्षीरविवेके तु हंसो हंसो बको बकः क वर्णः कः गायितुम् इच्छति अहम् इच्छामि किं वा ससेति यत्र विचारणीयम् वासप्रधानं खलु योग्यतायै पीताम्बरं वीक्ष ददौ स्वकन्या दिगम्बरं वीक्ष विषस्समुद्रः अन्तिम वर्णे द अस्ति कोऽपि गायतु अहं वक्तुम् इच्छामि ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयथे चैव षड्विधं प्रीतिलक्षणम् मवर्ण कः वक्तुम् इच्छति अहं वदामि मनसि वचसि काये पुण्यपीयूषपूर्णा त्रिभुवनमुपकार श्रेणीभिः प्रीणयन्तः परगुणपरमाणुन पर्वति कृत्य नित्यं निजहृदि विकसन्त सन्ति सन्तः कियन्त अन्तिम वर्ण त अस्ति कोऽपि वदतु अहं श्रावयितुं शक्नोमि त्रिनं खादति केदारे जलं पीबति पल्वले दुग्धं यच्छति लोकेभ्यो धेनुर्नोदने या वर्णे गायतु अन्ना भगिनी भवती वक्तुम् इच्छति वा आं भगिनि इदानीम् अहम् एव गायामि यद्यादाचरति श्रेष्ठः तदेवैतरो जनः सा यत्प्रमाणं कुरुते लोकस्तदानुवर्तते सुन्दरम् अग्रे द्वितीयं मण्डले नूतननियम अस्ति सुभाषितम् उक्त्वा तस्मिन् एकं पदम् अग्रिमे स्वीकरोतु द्वितीयस्य कृते ददातु एवमेव क्रमेण वयं क्रीडामः प्रारम्भे सर्वशृणोत्वा जम्बूफलानि पक्वानि पतन्ति विमले जले कपिकम्पितशाखाया गुलु गुग्गुलु गुग्गुलु एतस्मिन् सुभाषिते फलम् इति पदम् अस्ति अग्रिमे तद् पदम् उपयुज्य अन्य एकं सुभाषितं गायतु कः वक्तुम् इच्छति अहं वक्तुम् इच्छामि पुण्यस्य फलमिच्छन्ति पुण्यं नेच्छन्ति मानवाः फलं पापस्य नेच्छन्ति पापं कुर्वन्ति यत्नतः पुण्यं शब्दस्य कोऽपि सुभाषितं वदतु
अहम गायामि भगिनी। प्रथमेनार्जिता विद्या, द्वितीयेनार्जितं धनं, तृतीयेनार्जितं पुण्यं, चतुर्थे किं करिष्यति। एतस्मिन् सुभाषिते विद्या शब्दः अस्ति। का श्रावयितुम् इच्छति? अहं श्रावयामि। विद्याविबाधाय धनं मदाय शक्ति परीक्षां परिपीरनाय खलस्य साधो विपरीतमेत ज्ञानाय दानाय च रक्षणाय। एतस्मिन् सुभाषिते धनम् इति शब्दे श्रावयतु। अहं वदामि। जलबिन्दुनिपातेन क्रमशः पूर्यते घट, स हेतु सर्वविद्यानां धर्मस्य च धनस्य च। धर्मशब्द सुभाषितम् अहं श्रावयितुं शक्नोमि। न सा सभा यत्र न सन्ति वृद्धाः, वृद्धानते येन वदन्ति धर्मम्, नासो धर्मो यत्र न सत्यमस्ति, न तत्सत्यं यच्छलेनानुविद्धम्। एतस्मिन् सुभाषिते सत्यम् इति पदम् अस्ति। अन्ना भगिनी इति पदम् उपयुज्य अनेकं सुभाषितं गायतु। अस्तु भगिनी, सत्यं विषये अहं गायामि। सत्यं ब्रूयात् प्रियं ब्रूयात्, न ब्रूयात् सत्यम् अप्रियम्, प्रियं च नानृतं ब्रूयात्, एष धर्मः सनातनः। धन्यवादः। धन्यवादाः मेघना महोदये, स्मिता महोदये, स्वराली महोदये, जोनाली महोदये, आना महोदये, अश्विनी महोदये, स्वरूप महोदयः च। सर्वे भिन्न भिन्न देशेषु स्थित्वा अपि बहु सम्यक् रीत्या सुभाषित मन्ताक्षरी क्रीडितवन्तः। द्वितीयप्रश्नस्य समयः। भवन्तः प्रथमस्य प्रश्नस्य उत्तरं ज्ञातवन्तः इति चिन्तयामि। इदानीं द्वितीयः प्रश्नः। शापकारणवशात् ब्रह्मदेवस्य आराधनं भारते अपि अतिन्यूनं भवति, परन्तु अद्यतनभरतखण्डस्य बहिः एकः अतिप्राचीनः त्रिमूर्तिदेवालयः अस्ति, यत्र ब्रह्मा अपि विशिष्टरूपेण पूज्यते। अयम् आलयः कुत्र अस्ति? सर्वे प्रश्नं शृण्वन्ति वा, उत्तरं जानाति वा? अग्रे एकं सुन्दरं नाटकं पश्यामः। कृष्णः मृत्तिकां खादितवान्। हे असह्यमि पुत्र, त्वं मृत्तिकां किमर्थं खादितवान्? तव अग्रज अन्यानि मित्राणि च माम् उक्तवन्तः। हे अम्ब, अहं मृत्तिकां न खादितवान्। भवती मयि विश्वासं न करोति चेत् मम मुखे पश्यतु। यशोदा कृष्णस्य मुखे सम्पूर्णविश्वस्य दर्शनं कृतवती। तस्मिन् लघुमुखे खगान्, पर्वतान्, द्वीपान्, समुद्रान् च दृष्टवती। समग्रब्रह्माण्डस्य दर्शनं कृत्वा भयेन चिन्तितवती। एतत् किं स्वप्नम् अस्ति खलु? मम पुत्रस्य ऐश्वर्यं कोऽपि ज्ञातुं न शक्नोति। कृष्णः अतिचतुरः, अतः शीघ्रं विष्णोः मायाया विस्तारं कृतवान्। ततक्षणं यशोदा सर्वं विस्मृतवती। हे अम्ब, मां रक्षतु, गोप्यः मां ताडयन्ति। हे कृष्ण, त्वं किं करोषि? पुनः गोपि पीडितवान्। तत्र पश्यतु, यत्र घटेषु नवनीतानि दुग्धानि भवन्ति चेत् गोपीनां गृहेषु गत्वा नवनीतं खादितवान्। त्वं गोकुलस्य नृपस्य पुत्रः भवति। यत् वर्तनम् अहं न इच्छामि। इदानीं यत् कार्य पुनः न करिष्यामि इति वचनं मह्यं ददातु। धन्यवादाः पारुल् महोदये, डिम्पल् महोदये च। अग्रिमकार्यक्रमे
फीजी राज्ये भारत्याः संस्कृतिः कथं प्रचलति इति प्रदर्शयति। मम नाम जयश्री। अहं फिजी देशे वसामि। अत्र 15 वर्षेभ्यः अयं देशे अस्मि। फिजी एकः द्वीपः अस्ति। अयं देशः पसिफिक् महासमुद्रे अस्ति। बहु सुन्दरदेशम् अस्ति। अत्र 37% भारतीयाः सन्ति। शतवर्षं पूर्वं कर्मकराः इति आगतवन्तः। यद्यपि तेषां देशात् दूरः अभवन्, ते भारतीयसंस्कृत्या बहु सम्यक् अनुसरणं कुर्वन्ति। अयं देशे बहूनि देवालयाः सन्ति। इदानीम् अयं देशे अनेकाः रामायणमण्डलिकाः, हनुमानमण्डलिकाः च सन्ति। अत्र देवालयेषु श्रीरामनवमी, कृष्णजन्माष्टमी च बहु उत्साहेन स्थापयन्ति। फिजीदेशे होली, नवरात्रि, दीवाली च बहु सम्यक् रमन्ते। अत्र हिंदुस्तानी संगीत, तबला, हार्मोनियम, भरतनाट्यम, कथक च उपशिक्षित शिक्षकाः पाठयन्ति। अयं देशे न केवलं सङ्गीतकक्षाः सन्ति, परन्तु अन्यभारतीयभाषायाः कक्षाः अपि सन्ति, यथा हिन्दी, तमिलः, तेलुगु, गुजराति। फिजीदेशस्य हिन्दी अपि एका राष्ट्रीयभाषा अस्ति। यद्यपि फिजीदेशस्य भारतीयाः शतवर्षाय भारतदेशात् दूरः अभवन्, ते तदीयसंस्कृतिः अविस्मृतवन्तः। माम् एकः विषयः स्पष्टः अस्ति।
यत्र यत्र भारतीय अस्ति तत्र भारतीय संस्कृति अपि अस्ति। धन्यवादः। धन्यवादः जयश्री महोदये। फिजी देशे भारतीय संस्कृतिः प्रसारणार्थं कार्यक्रमान् सम्यक् प्रचलति। तद्दृष्ट्वा बहु आनन्दम् अनुभवामि। इदानीं माधवी महोदय तृतीय प्रश्नं पृच्छति। इदानीं तृतीयः एवं अन्तिमः प्रश्नः। यद्यपि अस्मिन् आलये सम्प्रति भगवत् आराधनं न भवति, तथापि समग्रे विश्वेसन् आलयेषु अत्यधिकतम विस्तीर्णमान आलयः कः इति पश्यामः चेत् एषः आलयः एव प्रथमं स्थानं प्राप्नोति। सम्पूर्णे विश्वे सन् आलयेषु अत्यधिकतम विस्तीर्णमान आलयः कुत्र अस्ति? धन्यवादाः माधवी महोदये। अग्रे माधुरी महोदया स्वामी विवेकानन्दस्य जीवनस्य विषये ज्ञापयति। अयं निजः परो वेति गणना लघुचित्सा उदारचरितानां तु वसुधैव कुटुम्बकम्। सत्यम् एतत्तु अस्माकं परम्परा अस्ति, भारतीयानां परम्परा। यत् अस्माकं गृहं सम्पूर्णं विश्वम् अस्माकं गृहम् अस्ति। सत्यमेव। आगच्छतु अद्य एकं कथां शृण्मः। प्रातः कालस्य समयः आसीत्। पौषमासस्य अतीव शीतदिवसः। कोलकाता नगरस्य राजपथेषु जनाः अटनार्थं गच्छति स्म। नरेन्द्रः अपि मार्गे गच्छति स्म। सहसा तस्य पादः किमपि वस्तु अस्पृशत्। सः व्यरमत्। सम्यक् दर्शनेन ज्ञातवान् यत् जीर्णशीर्णे वस्त्रावृता कोऽपि मानवः मार्गे पतितः। तम् उत्थापयन् सः उक्तवान्, उत्तिष्ठ बन्धो उत्तिष्ठ इति। नरेन्द्रः उक्तवान्, किन्तु सः अन्धः पङ्गुः चेतनाविहीनश्च आसीत्। तस्य मस्तकम् अपि रुधिरक्लीनम् आसीत्। नरेन्द्रः स्ववस्त्रेण तस्य मस्तके व्रणपट्टिकाम् अबध्यनात्। अनन्तरं स्वकम्बलेन ताम् आच्छादितुं चेतनायां प्राप्तवान्। तदा नरेन्द्रः उक्तवान्, भवान् कः? एतादृशी गतिं कथम् अभवत् इति पृष्टे सति सः वृद्धः नेत्रे शून्ये प्रसार्य निःस्वस्य च उक्तवान्, जन्म न अस्पृश्यः अशुभदर्शनः अस्मि। दुर्भाग्यशालिनः, मुखदर्शनेन भवतः एतत् दिनं व्यर्थम् अमङ्गलं च न भवेत्। तस्य नेत्राभ्याम् अश्रुधारा प्रवहति स्म। नरेन्द्रः तं सान्त्वयन् सोद्वेगम्, अरे जनम्ना एव कथम् अस्पर्शयता अपवित्रता अशुभदर्शनं च? वयं सर्वे ईश्वरस्य वरदपुत्राः। अस्तु, भवतः एतां दुर्गतिः के कृतवन्तः इति सः पृष्टवान्। अतः प्रभाते मङ्गलध्वनि श्रुत्वा मन्दिरम् एकस्मिन् भवनं प्रविष्टवान्। वृद्धः उक्तवान्, तत्र अशुभदर्शनः अपवित्रः अस्पृश्यः इति उक्त्वा मां ताडितवन्तः। अन्धत्वेन न ज्ञातवान् के आसन् ते इति। नरेन्द्रस्य हृदयः व्यथितः जातः। करुणया तस्य स्कन्धे स्वहस्तं निधाय, भवतः कुत्र गन्तव्यम् इति पृष्टे सः वृद्धः ज्ञापितवान् यत् सः रामकृष्णपरमहंसस्य आश्रमं गन्तुमिच्छति। नरेन्द्रः तं वृद्धं स्कन्धे निधाय गन्तव्यं प्रति प्रस्थितः। नरेन्द्रः कः? अहं चिन्तयामि भवन्तः सर्वे जानन्ति। सत्यम्, अस्माकं स्वामी विवेकानन्दः। प्राचीनकालतः भारतं जगद्गुरु इति रूपेण प्रतिष्ठितम् आसीत्। किन्तु यदा भारतीयाः जनाः अस्माकं गौरवं विस्मृतवन्तः, स्वगौरवं विस्मृतवन्तः, तदा विवेकानन्दः 1863 तमे ख्रिस्ताब्दे मातृभूमे गौरवं
स्वगौरवं स्वध्येयं पुनः प्रतिष्ठापितम्। अस्य सन्देशे युवकानां राष्ट्रचेतना जागृता। आध्यात्मिकता तु अस्य बालकस्य रक्ते एव आसीत्। संतशिरोमणे राष्ट्रसन्यासिनः अस्य महापुरुषस्य जन्म 1863 तमे ख्रीष्टाब्दे मकर संक्रांति शुभ पर्वणि जनवरी मासस्य द्वादश दिनांके कोलकाता नगरे गंगा तटे एकं संपन्न परिवारं अभवत्। तत्र सः विश्वधर्म महासभायां सः भारतस्य धर्म विषयकं ईश्वर विषयकं ज्ञानं स्वविचारान् संस्थापितवान्। अमेरिका निवासिनः मम भगिन्याः भ्रातरश्च इति शब्दे सम्बोधयामास्तदेव सर्वे जनाः उत्थाय करतलध्वनि ना विवेकानन्दस्य स्वागतम् अभिनन्दनं च कृतवन्तः। एतैः शब्दैः सः विश्वबन्धुत्वस्य अवधारणां स्थापितवान्। तस्य भाषणस्य मूलतत्त्वम् आसीत् भवन्तः जानन्ति सार्वभौमिक सहिष्णुता एवं स्वीकृति इति उक्तवती किल वसुदेव कुटुम्बकम् इति सः व्यवहारिकतया स्थापितवान्। सः राष्ट्रमेव एकदेवः एकमात्र देवः घोषितवान्। तत्र आगत्य सः युवकानां सम्बोध्य उक्तवान् मतभेदं त्यक्त्वा स्वशक्तिं धारयन्तु। स्वशक्तेः परिचयमात्रेण संसारे क्रान्तिः भवितुं शक्नोति। तिष्ठ जाग्रत् प्राप्य वराणि मोदत् लक्ष्यं प्राप्तुं प्रति अस्मान् प्रेरयति। पुनः दरिद्रदेवो भव इति अपि सः उक्तवान्। संता सर्वभूतेषु एतत् उक्तस्य लक्षणं तस्य इत्युक्ते फ्रीडम् अस्तु सर्वखल्विदं ब्रह्म तस्य कथनानि अस्ति अस्मान् सर्वदा प्रेरयति। भवन्तः चिन्तनम् अभवत् यत् अहम् एतस्य कथा कुत्र पठितवती अहम् अत्रैव पठितवती। विवेकानन्दस्य जीवनी भुवनमण्डले नवयुगमुदयतु भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दम। धन्यवादाः माधुरी महोदये। माधुरी महोदय बहु उत्तमरीत्या अस्मान् प्रश्नान् पृष्टवती। इदानीं प्रश्नस्य उत्तराणि जानीमः। साम्प्रतं भवन्तः त्रयाणां प्रश्नानाम् उत्तराणि ज्ञातवन्तः इति चिन्तयामि। एकवारं पुनरावलोकनं कुर्मः। प्रथमस्य प्रश्नस्य उत्तरम् एवम् अस्ति, भारतस्य बहिः सप्तर्षि आलयः रष्या देशे वहन्ती अस्ति वोल्गा नदी तीरे विद्यमान निज्नी नोवगरद् इति नगरे उपस्थितोस्ति। द्वितीयस्य प्रश्नस्य उत्तरं, नवमशताब्द्यां निर्मितः प्रम्बनन् देवालयः अद्यतनभरतखण्डस्य बहिः इण्डोनेशिया देशे स्थितः जावाद्वीपे विद्यमानः अस्ति, यत्र ब्रह्मदेवस्य अपि विशिष्ट आराधनं भवति। इदानीं तृतीयस्य एवम् अन्तिमस्य प्रश्नस्य उत्तरम्, सम्पूर्णे विश्वे सन् आलयेषु अत्यधिकतमविस्तीर्णमान आलयः अङ्कोर्वट् आलयः। अयम् आलयः चतुर्शतप्रहालाः अर्थात् 400 acres मध्ये कोम्बोडियादेशे अङ्कोर् इति प्रदेशे विद्यमानः अस्ति। एतानि सर्वाणि भारतस्य वैभवस्य स्पर्शपमात्राणि चिह्नानि एव। अस्माभिः अध्ययनं कृत्वा इतोपि अधिकं ज्ञातव्यम्। अस्याः क्रीडायाः भवन्तः आनन्दं प्राप्तवन्तः इति चिन्तयामि। धन्यवादः। बहवः धन्यवादाः माधवी महोदये। अग्रिमकार्यक्रमे वयम् एकं लघु कथां शृणुमः। स्वप्नगत भिक्षुक। एकस्मिन् ग्रामे एकः भिक्षुकः पत्न्या सह अवसत्। सः भिक्षाटनेन जीवनम् अकरोत्। एकदा सः पिष्टेन पूरितं घटम् आप्नोत्।
सह गृहम् आगत्य तस्य घटस्य बन्धनं रज्ज्वा कृत्वा सुखेन निद्रां प्रविष्ट आसीत्। तदा स्वप्ने एवं अचिन्तयत् अहम् एतद् घटस्य विक्रीय तेन धनेन अजद्वयेन क्रेष्यामि। कालानन्तरेण तेन अजद्वयेन अजसमूहः भविष्यति। अनन्तरं तेन अजसमूहेन धेनु क्रेष्यामि। ताभिः धेनुभिः अहम् अधिकं धनं प्राप्स्यामि। तेन धनेन गृहं यानं सर्वं क्रेष्यामि। ततः धेनूनां रक्षणाय गोपालकं नियोजिष्यामि। यदा सः मम वचनं न शृणोति तदा तम् अहं पादप्रहारेण दण्डयिष्यामि। इति चिन्तयन् सः भिक्षुकः पिष्टेन पूरितं घटं स्वयस्य पादेन अताडयत्। तदा पिष्टेन पूरितं घटं भग्नं, पिष्टं च नष्टम् अभवत्। कष्टेन विना फलं न प्राप्नुवन्ति तथा सदा कष्टं कृत्वा इति कथस्य नीतिशास्त्र अस्ति। धन्यवाद। धन्यवादाः स्वराली महोदये, स्वरूप महोदया च। एतस्याः सभायाः अन्तिमकार्यक्रमान् सम्प्रदानं सेली महोदया, अनुजा महोदया, पीयूष महोदयः च तालसमेत गीतेन कुर्वन्ति। नमो नमः। कविना गदी माडगुलकरेण लिखितं एकं बालगीतम् आवां संस्कृतभाषायां प्रदर्शकुर्वः। विद्या विना पाठशाला अत्र लक्ष गुरुवः। विद्या विना पाठशाला अत्र लक्ष गुरुवः। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। पशाम भवनं पिपीलकान् सुरा शृणवाम ताम्रमराण। पशाम भवनं पिपीलकान् सुरा शृणवाम ताम्रमराण। कुसुमानवर्णं दर्शयति खलु उड्डयन् पतङ्गः। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। सूचिमुखस्य निवास अधोमुख जलस्य उपरि तरति कीटकः। सूचिमुखस्य निवास अधोमुख जलस्य उपरि तरति कीटकः। नीलस्य समतर्तुं शक्नोति मण्डुकस्य शावकः। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। वने जूर्णाभय कथं वर्धते मूषकः खलु कुत्र शेते। वने जूर्णाभय कथं वर्धते मूषकः खलु कुत्र शेते। भाण्डागारम् अट्टकस्य खादित्वा समापयाम। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। वृक्षलताभिः पशुभिः खगैः सह मित्रत्वं करवाम। किरणेषु स्नानं प्राते करवाम द्विप्रहरितोत्कुपेतराम। किरणेषु स्नानं प्राते करवाम द्विप्रहरितोत्कुपेतराम। मिलत्ततहि विद्यां प्राप्तुं करवाम सङ्ग्रह। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। वृक्षलता पशुभिः खगैः सह मित्रत्वं करवाम। बहु सुन्दरं वर्णनमस्ति खलु? आम्, वयं पठितेषु सुभाषितेषु अपि कित्येकानि निसर्गस्य उदाहरणानि सन्ति। निसर्गतः नितान्तं ज्ञातुं शक्यते, केवलं तस्य निरीक्षणं करणीयम् आवश्यकम्। सत्यवचन। नकुलस्य एकम् उदाहरणं कथयामि। नकुलः इत्युक्ते आङ्ग्लभाषया मुङ्गुस्। निसर्गे नकुलस्य तथा सर्पस्य शत्रुत्वं सर्वे जानन्ति, परन्तु एतत् जानासि वा? नकुलाय यदि सर्पदंशं भवति तर्हि सः वने गत्वा सर्पगन्धा वनस्पत्याः सेवनं करोति।
अहो, कदाचित् एतस्मात् निरीक्षणात् अपि वनस्पत्याः औषधिगुणानां रहस्यं वैद्याः ज्ञातवन्तः। प्रायः एतेन मार्गेण एव प्राचीनम् आयुर्वेदशास्त्रं विकसितं स्यात्। बहूनि आधुनिकानि औषधानि अपि औषधिवनस्पतिभ्यः शुद्धीकृत्याः संयोगाः एव सन्ति। कुतूहलनीयविषयः खलु? अस्माकं सृष्टिः न केवलं रमणीया, किन्तु अस्मान् पाठयन्ति शिक्षिका नास्ति वा? सत्यवचनं, पशवः एतत् सम्यक् जानन्ति। ते कदापि सृष्टेः हानिं न कुर्वन्ति। ते आवश्यकं तदेव अन्नं खादन्ति, मानवस्य सम सङ्ग्रहणं न कुर्वन्ति। सृष्ट्याः कृते मनुष्यः एव अधिकतमः हानिकारकः अस्ति। आम्, सृष्ट्याः संवर्धनं करणीयम् आवश्यकम् इति तु वयं सर्वे जानीमः, परन्तु अहम् एकं किं कर्तुं शक्नोमि? मम एकस्य कार्येण किमपि भेदं न भवेत् इति सर्वे चिन्तयन्ति। एतत्तु कटु सत्यम्। प्रत्येकस्य कार्यस्य महत्त्वम् अस्ति। उदाहरणार्थं विद्युतः तथा जलस्य न्यूनतमम् उपयोगं करणीयम्। समीपे गन्तुं समये वाहनानाम् उपयोगं वर्जयेम। अस्माभिः पठितं सुभाषितं कथयति, जलबिन्दुनिपातेन क्रमशः पूर्यते घटः। स हेतुं प्रत्येकस्य कार्येण निसर्गस्य संवर्धनं कर्तुं शक्यते। धन्यवादः।